अथ भ्रमराष्टकस्तोत्रम् चाञ्चल्यारुणलोचनाञ्चितकृपा चन्द्रार्कचूडामणिं चारुस्मेरमुखां तत्पदा चञ्चचम्पकनासिकाग्रविलसन्मुक्ता मणिरञ्जिता श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये कस्तूरितिलकाञ्चितेन्दुविलसत् प्रोद्भासि फालस्थलीं कर्पूरद्रवमिश्रचूर्णकधिरामोदोलसद्वीटिका लोलापाङ्गतरङ्गितैरधिकृपा सारैर्नतानन्दिनी श्रीशैलस्थलवासिनीं भगवती श्रीमातरं भावये राजन्मत्तमरालमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमुकुटै राजत्पदाम्भोरुहा राजीवायतमन्दमण्डितकुचां राजादिराजेश्वरी श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये षट् ङ्गणदीपिकां शिवसतीं षड्वैरिवर्गापहा षट्चक्रान्तरसंस्थितां वरसुधां षड्योगिनीवेष्टिता षट्चक्रान्तितपादुकाञ्चितपदाम् षड्भावकां श्रीशैलस्थलमासिनीं भगवतीं श्रीमातरं भावये श्रीनाथादृतपालितत्रिभुवना श्रीचक्रसञ्चारिणीं ज्ञानासक्तमनोजयौवनलसद्गन्धर्वकन्याधृता दीनानामतिवेलभाग्यजननीं दिव्याम्बरालङ्कृता श्रीशैलस्थलवासिनीं भगवती श्रीमातरं भावये लावण्याधिकभूषिताङ्गलतिकां लाक्षालसद्रागिणीं सेवायात समस्तदेववनिता सीमन्तभूषान्विता भावोलासवशीकृतप्रियतमां भण्डासुरश्छेदिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये धन्यां सोमविभावनीयचरिता धाराधरश्यामला मुन्याराधनमेधिनीं समवतां मुक्तिप्रदानवृता कन्यापूजनसुप्रसन्नहृदयां काचीलसन्मध्यमां श्रीशैलस्थलवासिनीं भगवती श्रीमातरं भावये कर्पूरागरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्टोत्कृष्टसुपृष्टकर्मदहनां क्रिष्ट कामेश्वरीं कामिनी कामाक्षीं करुणारसाधृहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवती श्रीमातरं भावये गायत्रीं गरुडध्वजां गगनगाम् गान्धर्वगानप्रियां गम्भीरां गजगामिनीं गिरिसुतां गन्धाक्षतालङ्कृतां गङ्गागौतमगर्गसन्नुतपदाम् गां गौतमीं गोमती श्रीशैलस्थलवासिनीं भगवती श्रीमातरं भावये श्रीशैलस्थलवासिनीं भगवती श्रीमातरं भावये इति श्रीमश्शङ्कराचार्यविरचित भ्रमराष्टकस्तोत्रं सम्पूर्णम्